सुरभारती समुपासकाः प्रियाः श्रोतारः भवतां समेषां हार्दिकं स्वागतम् अभिनन्दनं च। आकाशवाण्याः संस्कृत साप्ताहिकीति श्रव्य संस्कृत पत्रिकायाः नूतनम् अङ्कम् आदाय उपस्थितः अस्मि अहं दिव्यानन्द झा। प्रियाः श्रोतारः अद्य मधुरेण आरम्भं कुर्मः। शृणुमस्तावत् सुभाषितमेकम्, तच्च सुमधुरेण स्वरेण प्रस्तौति मम सहयोगिनी लता। न सा सभा यत्र न सन्ति वृद्धा, वृद्धा न ते ये न वदन्ति धर्मम्। धर्मः स नो यत्र न सत्यमस्ति, सत्यं न तद्यच्छलमभ्युपैति। वह सभा नहीं है जहाँ वृद्ध न हो, वह वृद्ध नहीं जो धर्म न बताए, वह धर्म नहीं जिसमें सत्य न हो, और वह सत्य नहीं जिसमें छल हो। अहो साधु उक्तम्। मित्राणि, अग्रे सरामः सम्प्रति प्रसंग प्रभागं प्रति, यत्र लयतालपूर्वकं श्रीमद्भगवद्गीतापाठं करोति अस्माकं सहयोगी नरेन्द्र दत्त सीमवालः। न मे पार्थास्ति कर्तव्यम् त्रिषु लोकेषु किञ्चन, नानवाप्तमवाप्तव्यम् वर्त एव च कर्मणि। यदि ह्यहं न वर्तेयम् जातु कर्मण्यतन्द्रितः, मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम्, संकरस्य च कर्ता स्यामुपहन्यामि माः प्रजाः। सत्ताः कर्मण्यविद्वांसो यथा कुर्वन्ति भारत। अयि जागरूकाः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकः वृत्तान्तः। अद्य अशेष जगतः साप्ताहिक्यः वार्ताः आदाय उपस्थितः अस्ति अस्मदीयः सहयोगी पुरुषोत्तम शर्मा। प्रधानमन्त्री नरेन्द्र मोदी गुरुवासरे वाराणस्यां 1,500 कोटिरूप्यकाणां विविध परियोजनानाम् उद्घाटनं शिलान्यासं च अकरोत्। अत्रावसरे प्रधानमन्त्री अवोचत् यत् कौशलविकासः राष्ट्रियावश्यकता वर्तते। प्रधानमन्त्रिणा दृश्यांकनमाध्यमेन गुजराते महत्वपूर्ण रेल परियोजनाः लोकार्पिताः। एतासु परियोजनासु नवनिर्मितं गान्धीनगर रेलस्थानकं, रेलयानद्वयम् अथ च वैद्युतिक खण्डद्वयं च सम्मिलितानि सन्ति। विदेशमन्त्री एस जयशंकरः बुधवासरे ताजिकिस्तानस्य दुसाम्बे नगरे शंघाई सहयोग संघटनस्य उपवेशने उपातिष्ठत्। ततः परं भारत चीनौ वास्तविक नियन्त्रण रेखायाः विवादास्पद प्रकरणं साधयितुं सहमतौ अभवताम्। देशद्वयस्य विदेशमन्त्रिभ्यां वर्तमानस्थितौ विचारविमर्शो विहितः। उत्तराखण्ड प्रशासनेन कोविड संक्रमणं निध्याय अस्मिन् वर्षेऽपि कांवडयात्रा निरसिता। राज्यारक्षिबलेन अन्यराज्येभ्यः हरिद्वारे अनधिकृत प्रवेशः प्रतिषेधितः। सममेव प्रतिवेशि राज्येभ्यः सहयोगश्च अभियाचितः। देशे कोविड नियमोल्लंघनं निध्याय स्वास्थ्यमन्त्रालयेन जनस्वास्थ्यसेवासु विशेषावधानाय राज्यप्रशासनानि आदिष्टानि। स्वास्थ्यसचिवः राजेशभूषणः अवोचत् यत् कोविड संक्रमणं निराकर्तुं प्रबन्धनम् आवश्यकमस्ति। श्रुताः अस्माभिः साप्ताहिक्याः वार्ताः। मान्याः श्रोतारः, अद्य ज्ञानविज्ञानाख्ये साक्षात्कार प्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते विख्याताः सुकवयः डॉक्टर अरविन्द तिवारी महाभागाः। सम्प्रति अस्मदीय सहयोगिना डॉक्टर झा परमानन्देन साधितेन संवादमाध्यमेन जानीमः भारतीय ज्ञानप्रवाहं प्रति तिवारीवराणां विचारान्। नमो नमः सकलेभ्यः सहृदय श्रोतृजनेभ्यः। आकाशवाण्याः साप्ताहिकी कार्यक्रमस्य साक्षात्कार श्रृङ्खलायाः अन्तर्गतम् अद्य अस्माकं समक्षम् उपस्थिताः सन्ति
संस्कृत जगतः आधुनिक कवि परम्परायां सुख्यात नामानः कविकोविदाः डॉक्टर अरविन्द तिवारी महाभागाः बिहारस्य गोपालगंज जनपदे लब्धजन्मभिः सम्प्रति च उत्तरप्रदेशस्य बागपत जनपदे संस्कृत प्रवक्तृपदम् अलङ्कुर्वद्भिः एभिः महाशयैः निरन्तरं बहुभिः प्रकारैः संस्कृतवाण्याः सेवा विधीयते। भवद्भिः 22 संस्कृत काव्य ग्रन्थाः प्रणीताः, अनेकेषु कविमञ्चेषु काव्यपाठः कृतः, अमरवाणी संस्था संस्थापिता, काव्यामृत वर्षिणी नाम षाण्मासिकी संस्कृत पत्रिका च सम्पाद्यते। भवन्तः उत्तर प्रदेश संस्कृत संस्थान समेतैः अनेकैः प्रतिष्ठित संस्थानैः अनेकधा सम्मानिताः। तर्हि आगच्छन्तु अद्य वयम् ईदृशैः प्रतिष्ठितैः कविकोविदैः समम् आधुनिक संस्कृत काव्य जगतः दशां दिशां च आधृत्य संवाद सुखं प्राप्नुमः, स्वीय ज्ञानाभिवृद्धिं च विदद्मः। सर्वप्रथमं हार्दिकं स्वागतम् अभिनन्दनं च अस्मिन् कार्यक्रमे भवताम् आचार्यवराणाम्। सादरं सर्वेभ्यो नमः। आचार्याः, भवन्तः सुकवयः साहित्यकाराः सक्रियतया संस्कृत काव्य सर्जनायां संलग्नाः सन्ति। संस्कृत काव्यधारायाः सम्प्रति देशे का दशा? युगमिदं संस्कृत साहित्य सर्जना दृष्ट्या पूर्व भारतापेक्षया उन्नततरं क्षीणतरं वा दृश्यते। सम्प्रति च संस्कृत काव्य सर्जनायाः समक्षं कानि प्रमुखाणि समाह्वानानि सन्ति? प्रासंगिकं प्रश्नम् अपृच्छन् भवन्तः। सम्प्रति संस्कृत काव्यधाराया दशा उत्तमा वर्तते। उन्नततरं युगमिदं साहित्य सर्जन दृष्ट्या समृद्धं समवलोक्यते। यद्यपि बहूनि समाह्वानानि सन्ति, तथापि काव्यसर्जना सुरसरिदिव स्वगत्या यात्रां कुर्वती वर्तते इत्यत्र नास्ति सन्देहः। अतीव शोभनं व्याख्यातं भवद्भिः। आचार्याः, साहित्यं समाजस्य दर्पणो भवति इति श्रूयते। सम्प्रति समग्रमपि विश्वं कोविड महामार्याः सङ्कटं सम्मुखीकरोति। किं साम्प्रतिकी एषा समस्या, तत्समाधानं च कस्याञ्चित् स्वकवितायां वर्णितानि भवद्भिः? यद्येवं कृपया श्राव्यतां पद्यमेकं श्रोतृभ्यः। भवद्भिः कालानुरोधात्मकः कृतः प्रश्नोऽयं रोचते मे। कोरोना तु सुरसेव भाययति। इमामाश्रित्य कोरोना सन्देशमिति दूरभाषकाव्यं मया रचितमस्ति, यत्र 25,200 मन्दाक्रान्ताच्छन्दसि पद्यानि विलसन्ति। भवदादेशादेकं पद्यं श्रावयामि। बहिर्गमननिषेधकाले दूरभाषेण ब्रवीति पतिर्निजभार्याम्, भार्ये गेहे महितजनकः सेवनीयोऽति वृद्धो, माता सेव्या सलिलनयना सर्वथा पूजनीया, रक्ष्यो यत्नैश्चपलचपलो देवरः पुत्रकल्पः, कोरोनायः कुपितनयनात् कामये कोमलाङ्गी। अतीव मार्मिकं पद्यं भवताम्। आचार्याः, अद्यत्वे बहवः युवकवयः संस्कृत काव्य सर्जनायां संलग्नाः दृश्यन्ते। तेषां कीदृशः काव्यस्तरः? कश्च सन्देशः तेभ्यो दीयतां भवत्पक्षतः? अत्युत्तमं प्रश्नं पृष्टवन्तो भवन्तः। अद्यत्वे अनेके युवकवयः काव्यरचने दत्तचित्ता दृश्यन्ते। सर्वेऽपि एते अभिनन्दनार्हाः। दाक्षिणात्येषु डॉक्टर शङ्करराजारमणः, रामकृष्णपेजित्तायः, सुदर्शनचिपलुणकरश्चैते सारस्वताः। उत्तरे भारते डॉक्टर निरञ्जनमिश्रः, डॉक्टर रामविनयसिंहः, डॉक्टर सतीशकपूरः, बलरामशुक्लः, शैलेशतिवारी, अपरे अनेके सहृदयहृदयाह्लादकं काव्यं विरचयन्तः संस्कृतकाव्यसर्जनायाः श्रीवृद्धिं कुर्वन्ति। काव्यस्तर एतेषामन्येषां च बहूनां कवीनां श्लाघनीयो वर्तते। बहुशो धन्यवादाः आचार्यवर्येभ्यः भवद्भ्यः। आप्लाविताः वयं भवतां कविवचनपीयूषधाराभिः। भवन्तः साहित्यिकेषु क्रियाकलापेषु नितरां व्यस्ताः भवन्ति, तथापि आकाशवाण्यै भवद्भिः स्वीयो बहुमूल्यः कालो दत्तः। तदर्थम् आकाशवाणी पक्षतः श्रोतृजनपक्षतश्च भवद्भ्यः भूयो भूयो धन्यवादवचांसि विज्ञापयामि। बहुशो धन्यवादाः आचार्येभ्यः। सामोदम् आकाशवाण्यै भवद्भ्यश्च धन्यवादाः। डॉक्टर अरविन्द तिवारी महाभागानां प्रेरकानि वचनानि श्रुत्वा जाताः वयम् अतितराम् आप्लाविताः। चलो मिलकर एक शुरुआत करें, चलो एक फैसला
अयि संस्कृत समाराधकाः आगच्छन्तु संस्कृत दिग्दर्शनी प्रभागे यत्र विश्वस्मिन्नपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीय सहयोगिनी सुषमा कुमारी। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये स्नातकोत्तर व्याकरण विभागे च विद्यावारिधि हेतु प्रवेश परीक्षा साक्षात्कारं च सम्पन्नम्। भुवनेश्वरस्य भुवनेश्वर संस्कृत परिषद गूगल मीट द्वारा समायोजितं संस्कृत सम्मेलनमेकम् अत्र प्रोफेसर प्रफुल्ल कुमार मिश्रः आध्यक्षत्वेन विराजितवान्। संस्कृत जगति हर्षस्य विषयोऽयं वर्तते यत् श्रीमाता वैष्णोदेवी विश्वविद्यालये कटरा जम्मू कश्मीरे प्रवर्तमान आगामि सत्राय च कृते संस्कृत विभागस्य स्थापना सहैव MA संस्कृत पाठ्यक्रमः प्रारभ्यते। आवासीय विश्वविद्यालयोऽयं प्रकृत्याः सुरम्य वातावरणे स्थितः एतेन सहैव अध्ययन अध्यापनाय च अशेष देशे प्रतिष्ठितोऽस्ति। अत्र साक्षात् प्रणालिकया पञ्जीकरणम् अपि प्रारब्धो जायते। उत्कलस्थित्यां संस्कृत भारत्या प्रचार विभागेन आयोजितं विश्व प्रसिद्ध रथयात्रायाः संस्कृत भाषायां प्रसारणम्। अत्र परं हर्षस्य विषयो वर्तते यत् युवकवेः श्री युवराज भट्टराई द्वारा तोटक छन्दे विलिखित सरल मधुर श्रवण सुभग संस्कृत बाल कविता सुमधुर सस्रेण पठिता। बड़ौदा स्थिते महाराजा सयाजीराव विश्वविद्यालये वैशेषिक दर्शन विषये द्वितीये व्याख्याने वैशेषिक दर्शनस्य तत्त्वमीमांसा एवं सप्त पदार्थम् इति विषयम् अवलम्ब्य सम्मेलनम् एकम् आयोजितम्। साहित्य अकादमी पक्षतः समर्प्यमाणा आन्तर्जालिक साहित्य व्याख्यानमालायाः अन्तर्गतः कार्यक्रमः समायोजितः। एवमेव सर्वत्र अविरलं प्रवहतु संस्कृतधारा सन्ततम् इति वयं कामयामहे। अयि रसिकाः श्रोतारः, अद्य वयम् एकं सुमधुरं श्रीगणेशस्तवनं शृणुमः बालमनोवल्लरी प्रभागे। तदिदं लयतालपूर्वकं मधुरेण स्वरेण गायति द्वारकास्थस्य ML खन्ना GAV पब्लिक विद्यालयस्य छात्रः शान्तनु चटर्जी। नमामि ते गजाननम् अनन्तमोददायकं समस्तविघ्नहारकं समस्तघविनाशकं मुदाकरं सुखाकरं मम प्रियगणाधिपं नमामि ते विनायकम् हृदकमलनिवासिनं नमामि ते गजाननम् अनन्तमोददायकम्। मुक्तिमुक्तिदायकम् समस्तक्लेशवारकम् बुद्धिबलप्रदायकं समस्तविघ्नहारकं धूम्रवर्णशोभनम् एकदन्तमोहनं भजामि ते कृपाकरं मम हृदयविहारिणं नमामि ते गजाननम् अनन्तमोददायकम्। गजवदन शोभितं मोदकं सदा प्रियं वक्रतुण्डधारकं कृष्णतेजमोहनं विकटरूपधारिणं देववृन्दवन्दितं स्मरामि विघ्नहारकं मम बन्धमोचकं नमामि ते गजाननम् अनन्तमोददायकम्। सुराणां प्रधानं मूषकवाहनं रिद्धिसिद्धिसंयुतं भालचन्द्रशोभनं ज्ञानिनां वरिष्ठम् इष्टफलप्रदायकं सदा भावयामि त्वां सगुणरूपधारिणम्
सर्वविघ्नहारकं समस्तविघ्नवर्जितं विकटरूपशोभनं मनोजदर्पमर्दनं सगुणरूपमोहनं गुणत्रयातीतं नमामि ते मम प्रियगणेशं नमामि ते मम प्रियगणेशं मम प्रियगणेशम्। अहो कर्णप्रियं स्तवनम्। मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी मुदिता वेतालः प्रस्तौति राष्ट्रियैक्यद्योतकं संस्कृत हिन्दी राजस्थानी भाषा संगमम्। प्रथमं वाक्यमस्ति आयुर्वेदः प्राचीनतमा भारतीय चिकित्सा पद्धतिः विद्यते। पहला वाक्य है आयुर्वेद प्राचीनतम भारतीय चिकित्सा पद्धति है। राजस्थानी में आयुर्वेद भारतरी पुरानी चिकित्सा पद्धति है। द्वितीयं वाक्यमस्ति आचार्यौ चरक सुश्रुतौ प्रसिद्धौ आयुर्वेद वैद्यौ आस्ताम्। दूसरा वाक्य है आचार्य चरक और सुश्रुत आयुर्वेद के प्रसिद्ध वैद्य थे। राजस्थानी में इनरा प्रसिद्ध वैद्य आचार्य चरक और सुश्रुत हा। तृतीयं वाक्यमस्ति आचार्यः सुश्रुतः शल्य चिकित्सायाः प्रवर्तको विद्यते। तीसरा वाक्य है आचार्य सुश्रुत शल्य चिकित्सा के जनक कहलाते हैं। राजस्थानी में आचार्य सुश्रुत शल्य चिकित्सारा जनकः। चतुर्थं वाक्यमस्ति आचार्यः चरकः औषधानां विशेषज्ञः आसीत्। चौथा वाक्य है आचार्य चरक औषधियों के ज्ञाता थे। राजस्थानी में आचार्य चरक औषधियोरा ज्ञाताः। पंचमं वाक्यमस्ति एतयोः आचार्ययोः चिकित्सा पद्धतयः अधुनापि प्रासंगिक्यः सन्ति। पांचवा वाक्य है दोनों आचार्यों की चिकित्सा पद्धति आज भी प्रासंगिक है। राजस्थानी में दोई आचार्योरी चिकित्सा पद्धति आज तोई प्रासंगिक है। धन्यवादाः। मित्राणि, इदानीम् आन्वीक्षिकीत्याख्ये प्रभागे इतिहासगतानां कतिपयानां घटनानां स्मरणं क्रियते। जुलाई मासस्य 12 दिनाङ्के आसीत् भारतीय स्वतन्त्रता सेनानिनः, शिक्षाविदः, सुप्रसिद्ध राजनीतिज्ञस्य च सत्येन्द्र नारायण सिन्हा वर्यस्य जन्मदिवसः। जुलाई मासस्य 15 दिनाङ्के आसीत् भारतीय स्वतन्त्रता सेनानिनः, राजनीतिज्ञस्य च के कामराजस्य जन्मदिवसः। जुलाई मासे एव 16 दिनाङ्के आसीत् भारतीय स्वतन्त्रता संग्राम नायिकायाः अरुणा आसिफ अली इति नाम्ना प्रथितायाः अरुणा गाङ्गुल्याः जन्मदिवसः। सहृदयाः श्रोतारः, भवद्भिः सह संवाद प्रवर्तनस्य प्रत्यावर्तनवेला सम्प्रति समापन्नास्ति। इमं कार्यक्रमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृत साप्ताहिकीति कार्यक्रम विषये भवन्तः स्वकीयान् उद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल सङ्केतः अस्ति sanskritasaptahiki@gmail.com। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अङ्कम् आदाय पुनः उपस्थास्यामहे। भवेत् तावत् मङ्गलम्।